गुरुभ्यो नमः। विश्वकर्मो गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वन्दे श्रीविश्वकर्माणम् वाञ्छितार्थप्रदायकम् यस्य स्मरणमात्रेण विघ्ना दूरा भवन्ति। या विश्वकर्मणो भिन्ना या देवी मधुनः फलम् यया वाचस्पते सोऽबोत् ताम् गायत्रीम् भजे शिवाम्। मनुम् मयम् च त्वष्टारम् शिल्पिदेवम् दिवाकरम् ब्रह्मणस्तानमस्यामि सर्वकामार्थसिद्धये। ॐ श्री सर्वकलाधिपतये विश्वकर्मणे नमः। ॐ श्री गायत्र्यै नमः। ॐ श्रीमन्वादिपञ्चब्रह्मभ्यो नमः। ॐ श्री सानगादिपञ्चर्षिभ्यो नमः। ॐ प्रथमाचार्याय श्री भुवन विश्वकर्मर्षये नमः। ॐ श्री देवशिल्पि विश्वकर्मणे नमः। ॐ श्री कालहस्तमुनये नमः। ॐ श्री कालिकाम्बा कमटेश्वराभ्याम् नमः। ॐ श्री वैश्वकर्मण गुरुपरम्पराभ्यो नमः। ॐ भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागम् सस्तनूभिः विषेम देवयितम् यदायुः। स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मणे नमो अस्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्ति शान्ति शान्तिः।